ହାଇ ଫ୍ରେଣ୍ଡସ୍, ଗୁଡ଼୍ ମର୍ଣ୍ଣିଂ, ଜୟ ଜଗନ୍ନାଥ। ଆପଣମାନେ କେମିତି ଅଛନ୍ତି? ମୁଁ ବହୁତ ଭଲରେ ଅଛି, ଆପଣମାନେ ବି ବହୁତ ଭଲରେ ଥାଆନ୍ତୁ। ଆଜି ମୁଁ ଆପଣଙ୍କ ପାଇଁ ବହୁତ ଭଲ ଭିଡ଼ିଓଟେ ନେଇକି ଆସିଛି, ମାଆଙ୍କ ବ୍ରତ ଆଜି। ତ ଭିଡ଼ିଓଟି ଭଲ ଲାଗିଲେ ଲାଇକ୍, ସେୟାର, କମେଣ୍ଟ, ସବସ୍କ୍ରାଇବର କରିଦେବେ। ଚାଲନ୍ତୁ ଭିଡ଼ିଓଟି ଷ୍ଟାର୍ଟ କରିବା। ଭିଡ଼ିଓ କରୁଛୁ? ଘରେ ହାଟରେ ନେଲା, ହାଟରେ ନେଲେ 10 ଟଙ୍କା, 8 ଟଙ୍କା ଦେଉ, ଘରକେ ଗଲେ 20 ଟଙ୍କା। ହ୍ୟାଲୋ ଭାଇ, ପୂଜା ସରିଲା? ନାଇଁ କରି। କାହାର? 8480098633, 633। 633, ଦେଖ ନାଇଁ ନା। 840098 633, ହଁ। କି ନା ଦେବି ବୋତଲ। ଖାଲି ବାଦଲ ଲେଖିଦେଇଛ। ଓಂ ଦଧି ମଧୁଘୃତಂ ଚୈବ ପୟସ ଶର୍କରାଯୁତಂ ପଞ୍ଚାମୃତಂ ସମାନିତ୍ୟ ସ୍ନାନାର୍ଥେ ପ୍ରତିଗୃହୀତಂ। ଓಂ ଲକ୍ଷ୍ମୀଧରये ପଞ୍ଚାମୃତେନ ସ୍ନାନ ଭବିଷ୍ୟତ୍। ସବୁ ତ ଗଙ୍ଗା ପାଣି, ଚନ୍ଦନ, ମହୁ ଆଉ ଘିଅ, ଏଇଟା କଣ ମାରା ଘିଅ? ସେ ମାଙ୍କ ଜିନିଷରେ ଏଠି ଆମେ ମାଙ୍କୁ ସବୁ ଆମେ ଯଦି ଆମେ ପାରିବା, ତାଙ୍କ ଜିନିଷରେ ଆମେ କରୁଛୁ ନାଇଁ। ସେଇଠି ବସିଥା ଆଉ ଏଠି ଜାଗା ନାହିଁ ନା, ମତେ ପିଟିବେ ସେଠି ଗଲେ। ଓಂ ମଳାୟଞ୍ଚଳ ସମ୍ଭୂତ ଚନ୍ଦନାଗୁରୁ ସଂଯୁକ୍ତಂ ଚନ୍ଦନ ଦେବେ ଦେବେ ସେ ସ୍ନାନାର୍ଥେ ପ୍ରତିଗୃହୀତ୍वा। ଓಂ ଶ୍ରୀ ମା ଲକ୍ଷ୍ମୀ ଦେବେ ଗନ୍ଧ ଧେକେନ ସ୍ନାନ ଭବିଷ୍ୟତ୍। ଆଗେ ଫୁଲ ପାଣି ଛିଞ୍ଚି ଦିଅ ନା ହାତ। ମନ୍ଦାକିନ୍ୟା ଦଦ୍ବାରୀ ସର୍ବ ପାପ ହର ଶୁଭম ତଦଦି କଳ୍ପିତ ତୁଭ୍ୟ ସ୍ନାନାର୍ଥ ପ୍ରତିଗୃହୀତମ୍। ଓಂ ଶ୍ରୀ ଲକ୍ଷ୍ମୀ ଦେବେ ସୁଧଦେକେନ ସ୍ନାନଂ ନମଃ। ଆଉ ଗୋଟେ ଫୁଲ। ଦିବ୍ୟାମ୍ବର ନୂତନୈ କ୍ଷମନ୍ତୈ ମନୋହରಂ ଦୀୟମାନମୟ ଦେବୀ ଗୃହାଣଂ ଜଗଦମ୍ବିକେ। ସର୍ବଲୋକ୍ୟଦାଶକ୍ତିର୍ମାଦିବି ଶ୍ରୁତ୍वा ଦଦ୍ୟାମେ ତସ୍ମୈ ମହାଲକ୍ଷ୍ମୀ ମନୋହର କଞ୍ଚୁକୀମୁପବସ୍ତ୍ର ଚ ନାନାରତ୍ନ ସମନ୍ୱିତ ଗୃହଣାତ ମୟା ଦତ୍ତ ମଙ୍ଗଳେ ଜଗତେଶ୍ୱରୀ। ମା ଲକ୍ଷ୍ମୀ ଦେବେ କଞ୍ଚୁକେ ସମର୍ପୟାମି ରତ୍ନାକଙ୍କଣ ବୈଦୁର୍ଯ୍ୟ ମୁକ୍ତାହାର। संयुतानि च सुप्रसन्न मनसा दत्तानि श्री कृष्ण ओम श्री मां लक्ष्मी देवे आभूषण समर्पयामि। श्रीखंड गुरु कर्पूर मृगनाभि समानित्व विलेपन गृहस्तु नमस्ते भक्तवत्सले ओम नंद द्वारा धरा द्रष्टा नित्य पृष्ठा करी श्री चरण ईश्वरी सर्वभूतानि तुम्ही पद्म हे श्री ओम श्री लक्ष्मी देवे सुवासित गंधं नमः ओम रक्त चंदन ओम रक्त चंदन प्रणातं देवजवामहे निधिनातं निधिजवामहे वत्सो मम अहं जानि गर्भदा मातृमदासि गर्भदा स्वाहा गंगागणपतये नवदेवामहे प्रणातं देवजवामहे निधिनातं निधिजवामहे वत्सो मम अहं जानि गर्भदा मातृमदासि गर्भदा स्वाहा गंगागणपतये ओम गणनाथं गणपतिवामहे प्रणातं देवजवामहे निधिनातं निधिजवामहे वत्सो मम ओम नाहो मदानि गर्भदा मातृमदासि गर्भदा स्वाहा गंगागणपतये स्थापनं सन्निध्यानं अवगुण्ठनं जन्मुद्रं महामुद्रा परमीकरण ओम श्री गणपति पंचदेवता एष नैवेद्यं स्वाहा ओम आयुर्देहि जस देहि श्रियं देहि तुमेव च पुत्र पुत्र पपत्रां च देहि मे गणनायक ओम श्री गणपति देवता एष नैवेद्यं स्वाहा श्री सुराजदेवताय गणनाय हिरण्याय स्वाहा हिरणाय ओम ह्रीं श्री भूमित्राय देवताय वदुज्जवनाय स्वाहा गणपतिज्जवनाय ओम ह्रीं श्री गंधर्वादि देवताय वरुणवन्नाय रक्ताय स्वाहा गंधर्ववन्नाय रक्ताय देवताय स्वाहा ओम श्री वरुण देवताय स्वाहा ओम श्री आदित्यादि नवग्रह ठाकुरे नैवेद्यं स्वाहा ओम श्री इंद्रादि दश दिगपाल देवता नैवेद्यं स्वाहा ओम श्री माता ग्रामदेवी नैवेद्यं स्वाहा जगत माता नारायणी श्री यज्ञ नारायणाय देवताभ्यो नैवेद्यं स्वाहा। ठीक है राक्षस देवताय इंद्रवर्णाय श्री कृष्णाय स्वाहा इदं नैवेद्याय सत्यवर्णाय सप्रभाय स्वाहा। पश्चिमे ओम ह्रीं श्री कुपिशाच देवताय प्रभाय उत्थिताय स्वाहा। इदं वायवे ओम ह्रीं श्री सुराक्षस देवताय बहुरूपाय वर्णाय स्वाहा। इदं कुंड मध्ये ओम सहस्र शिक्षाय स्वाहा ओम षष्टिपुन्नाय स्वाहा। इदं षष्टिपुन्नाय ओम सहस्र शिक्षाय स्वाहा। इदं सहस्र ओम उत्तिष्ठपुरुषाय स्वाहा। इदं।